नमस्कार, आपल्या सगळ्यांचे संस्कृत टीचर यूट्यूब चॅनलमध्ये स्वागत आहे. आज आपण इयत्ता 6वीचा रुचिरा या पाठ्यपुस्तकातील 9वा हा पाठ हा क्रीडा स्पर्धा बघणार आहोत. होमा यूयं कुत्र गच्छथ इंदरः वयं विद्यालयं गच्छामः फेकनः तत्र क्रीडास्पर्धाः सन्ति वयं खेलिष्यामः. रामचरण किं स्पर्धा केवलं बालकेभ्यः एव सन्ति प्रसन्ना नहि बालिकाः अपि खेलिष्यन्ति. रामचरण किं यूयं सर्वे एकस्मिन् दले स्थ अथवा पृथक् पृथक् दले प्रसन्ना तत्र बालिकाः बालकाः च मिलित्वा खेलिष्यन्ति. फेकनः आम् बैडमिण्टन् क्रीडायाः सहभागिनी जूली अस्ति. प्रसन्ना एतदतिरिक्तं कबड्डी नियुद्धं क्रिकेटं पादकन्दुकं हस्तकन्दुकं चतुरङ्गः इत्यादयः स्पर्धाः भविष्यन्ति. इन्दरः हुमे किं त्वं न क्रीडसि तव भगिनी तु मम पक्षे क्रीडति. हुमा नहि मह्यं चलचित्रं रोचते परम् अत्र अहं दर्शकरूपेण स्थास्यामि. फेकन् अहो पूरनः कुत्र अस्ति किं सः कस्यामपि स्पर्धायां प्रतिभागी नास्ति. रामचरणः सः द्रष्टुं न शक्नोति तस्मै अस्माकं विद्यालये पठनाय तु विशेषव्यवस्था वर्तते परं क्रीडायै प्रबन्धः नास्ति. हुमा कथमपि न न्यायसङ्गतः पूरनः सक्षमः परं प्रबन्धस्य अभावात् क्रीडितुं न शक्नोति. इन्दरः अस्माकं तादृशानि अनेकानि मित्राणि सन्ति वस्तुतः तानि अन्यथा समर्थानि. फेकनः अतः वयं सर्वे प्राचार्यं मिलामः तं कथयामः शीघ्रम् एव तेषां कृते व्यवस्था भविष्यति. अत्र वयं शब्दार्थाः पश्यामः. स्पर्धा प्रतियोगिताये कॉम्पिटिशन्स यूयं तुम सब यू ऑल वयं हम सब वी ऑल खेलिष्यामः खेलेंगे शैल प्ले मिलित्वा मिलकर टुगेदर. नियुद्धं जूडो पादकन्दुकं फुटबॉल कन्दुकं वॉलीबॉल चतुरंगः चेस चलचित्रं सिनेमा मूवी. स्थास्यामि रहूंगा शैल स्टे द्रष्टुम देखने के लिए टू सी. न्यायसंगतः उचितः लॉफुल प्रॉपर तादृशानि वैसे. सिमिलर अन्यथा समर्थानि भिन्न तरीके से योग्य डिफरेंटली एबल. धन्यवादः. संस्कृत भाषा संबंधी अधिकाधिक वीडियो देखने के लिए चैनल को लाइक शेयर और सब्सक्राइब कीजिए.